ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वैदिकी प्रक्रिया इति प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य चतुर्थस्य अध्यायस्य द्वितीयः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः अभूत्। अस्मिन् पाठे वयं सर्वादौ वेषन्त हिमवद्भ्यामण इति सूत्रं पठितवन्तः। तत्र वेषन्त अपि च हिमवत् आभ्यां शब्दाभ्यां भवार्थे तत्र अण् इति प्रत्ययः भवति। तत्र वैषन्तीभ्यः स्वाहा हैमवतीभ्यः स्वाहा इति उदाहरणद्वयं साधितं। नाम वैषन्तीभ्यः इति हैमवतीभ्यः इति च साधितं। ततः स्रोतसो विभाषा डड्यौ इति अग्रे सूत्रं पठितं। नाम स्रोतस् इति शब्दात् भवार्थे ड्य अपि च ड्यत् इति एतत् प्रत्ययद्वयं भवति। पक्षे यत् इति प्रत्ययः अपि भवति इति तत्र उक्तं। डड्ययोस्तु स्वरे भेदः इति साक्षादेव तत्र ज्ञापितं। स्रोतसि भवः स्रोत्यः स्रोतस्यः इति उदाहरणद्वयं तत्र साधितं। ततः सगर्भसयूथसनुताद्यन् इत्यनेन सूत्रेण भवार्थे यन् इति प्रत्ययः विहितः। अयं नित् भवति। अतः अनुभ्राता सगर्भ्यः सगर्भ्य इति रूपं तत्र साधितम्। अनुसखा सयूथ्यः अत्र च सयूथ्य इति रूपं साधितं। ततः च योनः सनुत्य इति सनुत्य उत वा जिघत्नुः सनुत्य इति उदाहरणमत्र साधितं। तत्र नुत शब्दस्य अर्थः उक्तः नुतिः नुतिर्नूनम् इति। ततः नुत इत्यत्र नपुंसके भावे उक्तः इत्यनेन क्तप्रत्ययः भवति इत्यपि तत्र उक्तम्। ततः सगर्भादयः त्रयः अपि कर्मधारयाः भवन्ति। समानस्य छन्दसि इति सः नाम समानशब्दस्य कर्मधारये स इति आदेशः भवति। ततः भवार्थे अयं यन् प्रत्ययः भवति यतः अपवादः इत्युक्तम्। ततः तुग्राद् घन् इति सूत्रं पठितं। भवार्थे तुग्रशब्दात् घन् इति प्रत्ययः भवति। पक्षे यदपि भवति। आवह शमं वृषभं तुग्र्यासु इति बभ्रुचाः तुग्र्यास्त्विति शाखान्तरे इति तत्र तुग्र्याः इति रूपं तुग्र्यं तुग्र्यासु इति च रूपम् अत्र पठितं। नाम तुग्र्या इति एकः शब्दः तुग्र्या इति च अपरः शब्दः अत्र साधितः। धनाकाशयज्ञवरिष्ठेषु तुग्रशब्दः इति वृत्ति इति वृत्तिकारः कथयति। ततः अग्रे सूत्रं पठितम् अग्राद्यत् अग्रशब्दात् यत् इति प्रत्ययः भवति। गच्छौ चापि भवतः इति अग्रिमसूत्रद्वारा उक्तम्। अतः तत्र अग्रे भवः अग्र्यः इत्येकं रूपम् अग्रियः इति अपरं रूपम् अग्रीयः इति च रूपान्तरं तत्र दृष्टम्। ततः समुद्राभ्रात्खः इति अग्रिमं सूत्रं पठितं। समुद्रशब्दात् अभ्रशब्दाच्च भवार्थे भवे अर्थे तत्र घ इति प्रत्ययः भवति। समुद्रिया अप्सरसो मनीषिणां नानदतो अभ्रियस्येव घोषाः तत्र अभ्रियस्य अभ्रिय इति अपि च समुद्रिय इति रूपद्वयं साधितं। ततः बर्हिषि दत्तम् इति सूत्रं पठितम्। एतेन यत् प्रत्ययः भवति औत्सर्गिकः एव प्रागिताद्यत् इति। बर्हिष्येषु निधिषु प्रियेषु बर्हिष्य इति उदाहरणं तत्र साधितं। ततः दूतस्य भागकर्मणि इति अग्रिमं सूत्रं पठितं। भागोंशः दूत्यम् इति उदाहरणं तत्र साधितं। दूत्यः दूत्यमिति उभयथा अपि अत्र भागार्थे दूत्यः इति भवति। दूत्यम् इति कर्मार्थे भवति। नाम दूतस्य भागार्थे दूत्यः इति प्रयोगः दूतस्य कर्मार्थे दूत्यम् इति च प्रयोगः भवति इति पठितं। ततः रक्षो यातूनां हननि इति अग्रिमं सूत्रं पठितं। याते अग्ने रक्षस्या तनूः इति तत्र उदाहरणं पठितं।
रक्षस्या इति उदाहरणं साधितं। रक्षसां यातूनाञ्च हननी इत्येतस्मिन् अर्थे रक्षस्य अपि च अपरमुदाहरणं यातव्या इत्यपि साधितमत्र। ततः रेवती जगति हविष्याभ्यः प्रशस्ये इति अग्रिमं सूत्रं पठितं। तत्र रेवत्यादिभ्यः प्रशस्ये अर्थे भवे अर्थे गम्यमाने प्रशस्यार्थे गम्यमाने तत्र भवे इत्येतस्मिन् अन्ये अर्थे च नाम तत्र यत् इति प्रत्ययः भवति इति पठितं। रेवत्यादीनां प्रशंसनं रेवत्यं जगत्यं हविष्यम् इति इमानि उदाहरणानि क्रमशः प्रकृते साधितानि। ततः तत्र असुरस्य स्वम् इति अग्रिमं सूत्रं पठितं। तत्र असुरशब्दात् षष्ठीसमर्थात् स्वम् इत्येतस्मिन् अर्थे यत् इति प्रत्ययः भवति इत्युक्तम्। असुर्यं देवेभिर्धायि विश्वम् असुर्यम् इति रूपं तत्र साधितं। ततः मायायां तु यत् न भवति अण् भवति इति मायायामण् इत्यनेन सूत्रेण अण् प्रत्यये सति आसुरी माया अण्णन्तलक्षणे ङिपि सति आसुरी इति रूपं तत्र अस्माभिः साधितं। ततः अग्रे अग्रिमं सूत्रम् अस्माभिः पठितं। तद्वानासामुपधानो मन्त्र इतीष्टकासु लुक्चमतोः इति। तस्य अर्थः दृष्टः यत् मत्वन्तात् प्रथमासमर्थात् आसाम् इति षष्ठ्यर्थे यत् स्यात्। यत् प्रथमार्थम् उपधानो मन्त्रश्चेत् स भवति यत् तदासामिति निर्दिष्टम् इष्टकाश्चित्ता भवन्ति। इष्टकाश्चिता इति भवेत् इति भावयामि। अस्तु, मतोश्च लुक् भवति इति अयमर्थः दृष्टः। वर्चस्याः इत्यस्य रूपस्य ऋतव्याः इत्यस्य च रूपस्य सिद्धिः अपि अस्माभिः गते पाठे कृता वर्तते। तत्र अधुना प्रकृते व्याख्याता किञ्चित् एतद् उदाहरणद्वयविषये कथयन्नस्ति। ततः परं सः काशिकाग्रन्थस्य हरदत्ताचार्यस्य विचारान् अत्र उपस्थापयिष्यति कांश्चन। तत्र एतावान् विषयः अस्माकं गते पाठे प्रवृत्तः अयं। द्वितीयः पाठः चतुर्थस्य अस्य अध्यायस्य वैदिकी प्रक्रियायाम् अत्र सम्पन्नः। अधुना तावत् अग्रे तत्र अस्माकं क्रमे वैदिकप्रक्रियायाः अस्याः चतुर्थस्य अध्यायस्य तृतीयः पाठः आरब्धः भवति। गतपाठस्य अन्त्यव्याख्यायाः पङ्क्तयः इत्थमासन्, ताः अपि किञ्चित् वदामि। मायायामण मीयते न येति माया असदर्थप्रकाशनशक्तिः माङः औणादिको यः तस्यां वाच्यायाम् असुरशब्दादण् स्यात् पूर्वसूत्रापवादः आसुरीति टिड्ढाणेति ङीष तद्वानासा मत्पन्तात् प्रथमासमर्थादासामिति षष्ठ्यर्थे यत् स्यात् यत् प्रथमासमर्थमुपधानो मन्त्रश्चेत् स भवति यत् तदासामिति निर्दिष्टमिष्टकाश्चिता भवन्ति मतोश्च लुकु इति एतावत्पर्यन्तं व्याख्याभागञ्च गते पाठे पठितवन्तः। अस्तु, अग्रे पठामः। व्याख्याता कथयति वर्चस्वान् इति। वर्चश्शब्दः यस्मिन् मन्त्रे अस्ति वर्चस्वान्, सः मन्त्रः वर्चस्वान् भवति। कुम्भेष्टकोपधानमन्त्रः इत्यपि उच्यते तस्य मन्त्रस्य कृते। कुम्भस्य इष्टकानाम् उपधानमन्त्रः सः भवति। भूतञ्च स्थभव्यञ्च स्थदेवस्य च सवितुः प्रसवे इत्यादिकः नाम इत्यादिरूपेण सः मन्त्रः पठ्यते वेदे। उपधीयते अनेन इति उपधानं चयनं रचनम् इत्यर्थः। ऋतव्या इति ऋतुशब्दः ऋतुशब्दो यस्मिन् मन्त्रे अस्ति सः ऋतुमान् स च मधुश्च माधवश्चेत्यादिकः वेदे आयाति अयं मन्त्रः।
ऋतुमानुपधानो मन्त्र आसाम् इष्टकानां मृतव्याः तद्वान् इति किं मन्त्रादेव समुदायान् मा भूतिति काशिका। नाम तद्वान् इति कुतः उच्यते चेत् मन्त्रादेव भवेत्, समुदायान् न भवेत्। सम्यक्। अयं यत् अपि च मतुपः लुक् इति भावः। अतः प्रकृते तद्वान् इति दलग्रहणं सूत्रे कृतं वर्तते इति काशिकाकारः कथयति। इतः अग्रे हरदत्तस्य नाम काशिकायाः पदमञ्जरी इत्याख्यायाः व्याख्यायाः रचयिता हरदत्तः भवति। सः हरदत्तः अत्र कांश्चन विचारान् कथयति। तान् विचारान् ततः स्वीकृत्य अत्र अस्माकम् अयं व्याख्याता जयकृष्णमहोदयः अत्र उपस्थापयन्नस्ति। कथयति ननु अपि च जयकृष्णः नाम यः उपव्याख्याता अस्ति अहं, सः अपि जयकृष्णः एव, परन्तु अहं तु अस्य व्याख्यातुः विषये कथयन्नस्मि। सः जयकृष्णमहोदयः अस्ति। अग्रे कथयति ननु तद्वान्नित्यस्मिन्नसति समर्थानां प्रथमाद्वा इति वचनात् आसाम् इति प्रथमानिर्दिष्टत्वात् षष्ठ्यन्तात् इष्टकाभिधायिनः उपधामन्त्रे प्रत्ययः स्यात् इति वाक्यार्थः स्यात्। नाम तद्वान् इत्यस्मिन् न सति, नाम इति दलनिवेशः यदि न क्रियेत एवं खलु तदा इमाः अनिष्टताः स्युः इति उच्यमानमस्ति अत्र। कथयति तथा च समुदायान् न प्राप्नोति इति चेत् सत्यं, समुदायात् न प्राप्नोति चेत् सत्यं। कथयति आसाम् इति प्रथमं न करिष्यते इति मत्वा प्रश्नप्रतिवचने ततश्चोपधानो मन्त्रः आसाम् इष्टकासु लुक्चमतोः इति योगः करिष्यते। तथा च तद्वान् इत्यस्याभावे भूतञ्च स्थ भव्यञ्च स्थ इत्ययम् उपधानो मन्त्रः आसाम् इष्टकानाम् इति वाक्यं स्यात्। तथा चेति न अत्र प्रकृते हरदत्तस्य एव वचने इति चिन्तयामि। तथा चेति न अथवा काशिकायां तथा चेति यदि उक्तं स्यात् तद् इङ्गितं कृतं स्यात् तत्र पदमञ्जर्याम् इति, सापि एकवारं तस्याः मूलमपि द्रष्टव्यं। तथा चेति न परामृष्टान् मन्त्रसमुदायादेव प्रत्ययः प्राप्नोति इति भावः। नाम मन्त्रसमुदायात् प्रत्ययः प्राप्नोति, अपेक्षितस्तु मन्त्रसमुदायात् न, परन्तु तद्वच्छब्दः यः वर्तते तस्मादेव तत्र प्रत्ययः यत् इति अपेक्षितः, येन वर्चस्याः ऋतव्याः इत्येवम् उदाहरणानि लभ्येरन्। तदर्थं तद्वान् इति दलनिवेशः अत्र कृतः वर्तते इत्यत्र हरदत्ताचार्येणापि विशिष्टाः युक्तयः अथवा विशेषेण विमर्शः कृतः वर्तते इति भावः। ततः अग्रे उपधान इति किं, इदानीं तद्वान् इति नोच्यते तर्हि का आपत्तिः इति उक्तं। मन्त्रसमुदायान् मा भूत् इति तत्र अस्माभिः स्पष्टता प्राप्ता। इदानीम् उपधान इति कुतः उक्तं तद् उच्यते। वर्चस्वत् अभिमन्त्रणम् आसाम् इत्यत्र मा भूत्। शिवेन मा चक्षुषा इत्यनुवाकः कुम्भेष्टकाभिमन्त्रणे विनियुक्तः मन्त्रः। तर्हि नाम तद् वर्चस्वत् अभिमन्त्रणम् आसाम् इत्येवं रीत्या विग्रहवाक्यात् अयं प्रत्ययः न स्यात्, तदर्थम् उपधानः इत्युक्तम् इति अयं कथयन्नस्ति। अथवा वर्चस्वत् अभिमन्त्रणम् आसाम् इत्यस्मिन् अर्थे मा भूत् इति वा अत्र ग्राह्यम् इति चिन्तयामि। अग्रे कथयति शिवेन मा चक्षुषा इत्यनुवाकः अस्तु। अग्रे पठामः। कुम्भेष्टकाभिमन्त्रणे विनियुक्तः मन्त्र इति किम्? अस्तु, मन्त्र इति किम् इति विचारणीयमस्ति। अङ्गुलिमान् उपधानो हस्तः आसाम् इत्यत्र मा भूत् नाम इत्येतस्मिन् अर्थे अपि तत्र प्रत्ययः यत् इति प्रत्ययः न भवेत् इत्येतदर्थं मन्त्रः इत्युक्तम्।
इष्टकास्विति किम् इष्टकास्विति किमर्थमुक्तं सूत्रे एकैकस्यापि दलस्य अत्र प्रयोजनमुच्यमानं वर्तते दलप्रयोजनमुच्यमानं वर्तते वर्चस्वानुपधान आसां शर्कराणाम् इत्यत्र मा भूत् एवं रीत्या एतस्मिन् अर्थे च सः प्रत्ययः न स्यात् इदानीम् इति करणम् अस्ति खलु मन्त्रे इति इष्टकासु इति करणं नियमार्थं नाम इति यत् पठितं वर्तते सूत्रे तद् नियमार्थं वर्तते कः नियमः पश्यामः अनेकपदसम्भवे केनचिदेव पदेन तद्वान् मन्त्रो गृह्यते न सर्वेण इति नियमार्थम् इति करणं कृतं वर्तते मतुब् ग्रहणम् उत्तरार्थम् अश्विमान् इत्यत्र मतुपः एव लुक् यथा स्यात् इनेर्मा भूत् इह तु मत्वन्तात् प्रत्ययविधानात् तस्यैव लुक् भविष्यति अतः मतुग्रहणं किमर्थमत्र कर्तव्यं वर्तते अतः उत्तरसूत्रे मतुपः अनुवर्तनं गच्छेत् तदर्थमत्र मतुग्रहणं कृतं वर्तते इति भावः अतः किञ्चित् हरदत्तस्य मतमपि पुरस्कृत्य किञ्च प्रकृते सर्वेषामपि दलानाम् अथवा निवेशितानां पदानां प्रयोजनं सयुक्तिग्रन्थकारः अत्र दर्शितवान् व्याख्याता दर्शितवान् अथवा सुबोधिनीग्रन्थकारः दर्शितवान् समीचीनम् अस्तु तर्हि एतावान् विशेषः व्याख्यासहितः अस्मिन् सूत्रे भवति अधुना वयम् अग्रिमं सूत्रम् अत्र पठामः तत्र व्याख्याता इङ्गितं करोति अश्विमान् नाम तदेव अव्यवहितम् अग्रिममेव सूत्रं भवति साक्षात् सूत्रं पठामश्चेत् अश्विमानन् इत्यस्ति प्रकृते अश्वि अस्य अस्ति इति अश्विमान् अश्वि इति कश्चन शब्दः यस्य वर्तते सः अश्विमान् इति भवति प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति अण् इति प्रथमान्तं च पदं भवति तद्वानासामुपधानो मन्त्र इति इष्टिकासु लुक्चमतोः इति समग्रमपि सूत्रमत्र अनुवर्तते छन्दसः विषयः वर्तते भवेत् छन्दसि इत्यतः आरभ्य तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च विषयाः प्रकृते सम्बध्यन्ते एते नाम अनुवृत्त्या लभ्यन्ते इति अतः गतस्य सूत्रस्य अर्थः स्फुटश्चेत् अस्यापि सूत्रस्य अर्थावगमने तत्र क्लेशः एव नास्ति प्रत्ययभेदः अस्ति शब्दभेदश्च वर्तते सम्यक् व्याख्याता कथयति अश्विशब्दः यस्मिन् मन्त्रे अस्ति सः अश्विमान् मन्त्रः स च ध्रुवक्षितिरित्यादिः तत्र अश्विशब्दः आयाति प्रथमान्ताद् अश्विमच्छब्दात् आसाम् इति षष्ठ्यर्थे अण् स्यात् यत् प्रथमानिर्दिष्टमुपधानो मन्त्रश्चेत् स भवति यत् तदासामिति निर्दिष्टम् इष्टकाश्चेताः भवन्ति मतोश्च लुकु इष्टकाश्चित्ताः भवन्ति इति पूर्वं चित्ताः इति पाठः आसीत् खलु मतोश्च लुक् भवति इति पूर्वं यथा सूत्रार्थः ज्ञातः तद्वदेव प्रकृते वर्तते भेदः नास्ति प्रत्ययस्य भेदः वर्तते मन्त्रे च अश्विशब्दः अपेक्षितः तावदेव अन्यानि कार्याणि तु सर्वाणि पूर्वदेव सन्ति न वा इति अस्ति विशेषः उदाहरणम् इङ्गितं करोति उदाहरणे इङ्गितं करोति अश्विनीरुपदधातीति मूले अस्ति खलु अश्विनीः उपदधाति एवं खलु कथयति अश्वशब्दात् अत इनिठनौ इत्यर्थे इनिः सम्यक् तदन्तात् मतुपु अश्विमान् सः उपधानः मन्त्रः आसाम् इष्टकानाम् इति विगृह्याणि विहिते मतोश्च लुकि कृते इनण्यनपत्येति प्रकृतिभावः एवं खलु
कथं समग्र नाम अश्वी अस्य अस्ति इति उक्तं खलु मतुप् कृतः अश्विमत् इति शब्दः जातः अश्विमान् उपधानमन्त्रः आसाम् इष्टकानाम् अश्विमत् सु इति भवति अश्विमानन इत्यनेन सूत्रेण मतुप् प्रत्ययः अपि च मतुप् प्रत्ययस्य लुक् अपि च अश्विन् शब्दात् अण इति भवति अश्विन् आदिवृद्धिः आश्विन् आश्विना इनण्यनपत्ये इत्यनेन प्रकृतिभावः भवति इति कृत्वा आश्विन् इत्यत्र यः इन् अस्ति तस्य नस्तद्धिते इत्यनेन टेर् लोपः न भवति आदिवृद्ध्यादिकं कृत्वा आश्विन् इति भवति अपि च अण्णन्तलक्षणः ङीप् अत्र भवति आश्विनी इति स्त्रीलिङ्गे जायते आश्विनीः इति प्रयोगः अत्र भवति उपदधाति इति तु क्रियापदम् अस्ति सम्यक् इति अयं कश्चन विशेषः प्रकृते वर्तते इदानीं वयम् अग्रिमं सूत्रं पठिष्यामः अग्रे सूत्रं भवति व्याख्याता इङ्गितं करोति वयस्यासु मूलं पश्यामश्चेत् वयस्यासु मूर्ध्नो मतुपु इति अस्ति सूत्रम् सम्यक् वयस्यासु इति सप्तम्यन्तं वर्तते मूर्ध्नः इति पञ्चमी विभक्तेः एकवचनं वर्तते मूर्धन् इति शब्दस्य मतुप् इति च प्रथमाविभक्तेः एकवचनान्तं भवति तद्वानासामुपधानो मन्त्रितीष्टिकासु रुक्चमतोः इति समग्रं सूत्रम् अत्र अनुवृत्त्या लभ्यते छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र भवन्ति सम्यक् ततः सूत्रार्थः द्रष्टव्यः व्याख्याता अस्मत्सारल्याय सूत्रार्थं कुर्वन्नस्ति पश्यामः वयस्वानुपधानो मन्त्रः वयस्वान् उपधानः मन्त्रः आसाम् इष्टकानां ताः वयस्याः तासु अभिधेयासु प्रथमासमर्थात् मतुबन्तमूर्धशब्दात् आसामिति षष्ठ्यर्थे मतुप् स्यात् यत् प्रथमानिर्दिष्टम् उपधानः मन्त्रश्चेत् स भवति यदासाम् इति निर्दिष्टम् इष्टकाश्चेत्ता भवन्ति इष्टकाश्चेत्ताः भवन्ति इत्यस्य सर्वत्र अतः पूर्वं मम भ्रान्तिः कुतः जाता प्रथमे नाम तद्वानास इत्यत्र इष्टकाश्चित्ता भवन्ति तत्र चि इति नास्ति एवं खलु तत्र चे इति कर्तव्यम् इष्टकाश्चेत् ताः भवन्ति तदेव अन्यथा अर्थसङ्गतिः न भवति खलु अस्तु समीचीनम् अतः एषः विषयः अत्र स्फुटतया ज्ञेयः अस्तु यस्मिन् मन्त्रे मूर्धशब्दः वयश्शब्दस्य विद्यते सः मूर्धवान् वयस्वान् सम्यक् यथा मूर्धा वयः प्रजापतिश्छन्द इति तत्र वयस्वच्छब्दात् इव मूर्धवच्छब्दादपि पूर्वेण यति प्राप्ते मतु विधीयते इति वक्तव्यं खलु विधीयते इत्याशयेनाः यस्मिन् मन्त्रे इति एवं खलु तत्तु बहु अग्रे अस्ति यस्मिन् मन्त्रे इति परन्तु ततः पूर्वमस्माभिः उदाहरणं साधनीयं खलु तद्वानासामिति पूर्वसूत्रमनुवर्तते इति मूले उक्तं खलु अस्तु सः विषयः अस्माभिः उक्तः मतोरिति पदमावर्त्य पञ्चम्यन्तं बोध्यं सम्यक् पञ्चम्यन्तं तत्पदमत्र भवति मूलेपि सूत्रार्थः उच्यमानः अस्ति खलु मतुबन्तः यः मूर्धशब्दः सम्यक् ततः मतुप् स्यात् प्रथमस्य मतोः लुक् च सम्यक् नाम अत्र मतुप् द्वयं भवति मतुबन्तः मूर्धशब्दः अपेक्षितः ततः अपि मतुप् भवति प्रथमस्य मतोः लुक् भवति वयश्शब्दवत् मन्त्रोपधेयासु इष्टकासु सम्यक्
यस्मिन् मन्त्रे मूर्धवयशब्दौ स्तः तेन उपधेयासु इति। तदेव यस्मिन् मन्त्रे मूर्धवयशब्दौ स्तः तेन उपधेयः, नाम मूर्धशब्दः वयशब्दः च अपेक्षितः इति। अत एव या मूर्धा वयः प्रजापतिश्छन्द इत्यत्र मन्त्रशब्दः नाम मूर्धन् शब्दः अपि अस्ति, वयस् इति शब्दोऽपि वर्तते एव खलु। एवं खलु तत्र कथयति व्याख्याता, नाम पूर्वेण यति प्राप्ते मतु विधीयेत इत्याशयनाः यस्मिन् मन्त्रे इति मूर्धन्वतीरिति प्रयोगः कः? मूर्धन्वतीः उपदधातीति प्रयोगः। द्वितीया विभक्ते बहुवचनान्तमिदं मूर्धन्वतीः। सम्यक्। अनो नुट् इति नुडागमः एवमुच्यमानमस्ति यत् नाम अत्र मूर्धा अस्यास्ति इति मूर्धन्वत् इति शब्दः निर्मीयते खलु मतुबन्तः। तर्हि मूर्धवान् उपधानमन्त्रः आसाम् इष्टकानाम् इति विग्रहे वयस्यास मूर्धनो मतु इत्यनेन सूत्रेण मतुप्रत्ययः भवति। तर्हि मतुपः लुक् भवति, एवं खलु। एकः मतुप् तु तथैव तिष्ठति, अतः मूर्धन्वत् इति जायते, तस्य मकारस्य वत्वं भवति। उगितश्च इत्यनेन उगिदन्तलक्षणङीपत्र भवति, मूर्धन्वती इति भवति, एवं खलु। मूर्धन् शब्दस्य विषये कथयन् अस्ति वा एषः? अनो नुट् इति नुडागमः मूर्धन् शब्दे नुडागमः भवति इति कथयन् अस्ति प्रायः। कः? व्याख्याता। मूर्धवतः इति वक्तव्ये भाविनं मतुबुल्लुकं चेतसि कृत्वा मूर्ध इत्युक्तम्, एवं खलु। क्व मूर्धन्वतीति नाम मूर्ध इत्युक्तं क्व सूत्रे वयस्यासु मूर्धो मतुप्। वस्तुतः वयस्यासु मूर्धवतः मतुप् इति वक्तव्यं, परन्तु भाविनं मतुबुलुकं चेतसि कृत्वा मूर्ध इति सूत्रे उक्तं वर्तते इति व्याख्यात्रा इदं रहस्यम् अत्र अनावरितं, नाम तस्य स्पष्टता कृता। सम्यक्। इति एतत् सूत्रगतः विशेषः भवति। किमपि नास्ति, मन्त्रे मूर्धन् शब्दः वयस् इति च शब्दः अपेक्षितः। अतः कार्यं सर्वं पूर्ववदेव अस्ति, कार्यं नूतनं नास्ति। नूतनं नाम तदेव मतुवन्तात् मतुः भवति, प्रथमस्य मतुपः लुक् भवति इत्यपि विशेषः प्रकृते वर्तते, सोऽपि अवगन्तव्यः। समीचीनं। प्रयोगस्तु अत्र मूर्धन्वतीः इति भवति। अग्रिमसूत्रमधुना पठामः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। कथयति मत्वर्थे, मूले पश्यामश्चेत् मत्वर्थे मासतन्वोः इत्यस्ति सूत्रम्। मत्वर्थे इति सप्तम्यन्तं भवति। मतोः अर्थः मत्वर्थः, तस्मिन् मत्वर्थे मासतन्वोः इति तत्र सप्तमी विभक्तेः द्विवचनम् इति चिन्तयामि। मासश्च तनूश्च मासतन्वौ तयोः मासतन्वोः इति। यत् प्रत्ययस्य क्षेत्रमिदं भवति छन्दसि इति भवेत्। छन्दसि इत्यतः आरभ्य आपादसमाप्तिं यावत् अस्ति इति वयं जानीमः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति च अनुवर्तते। नाम मासः इति तनूः इति च प्रत्ययार्थविशेषणत्वेन यदि भवति, अथवा प्रकृतिप्रत्ययस्य समुदायद्वारा मासार्थः तन्वर्थः च यदि अभिधेयः भवति, तदा मतुप्रत्ययस्य अर्थे प्रथमान्तात् प्रातिपदिकात् यत् इति प्रत्ययः भवति छन्दसि विषये गम्यमाने इति विशेषः अत्र वर्तते। नाम सूत्रार्थः अवगन्तव्यः। व्याख्याता किं कथयति पश्यामः। यस्मिन् अर्थे मधुविहितः तस्मिन् अर्थे प्रथमान्तात् यत् स्यात् मासतन्वोः अभिधेययोः।
ननु प्रथमासमर्थम् इति कस्मादागतम् इति चेत् मत्वर्थग्रहणात् इति अवेहि, नाम इति जानीहि। ततश्च कृषिचमितनिधनि सर्जि खर्जिभ्य ऊः इति ऊकारान्तस्तनुशब्दः सूत्रे निर्दिष्टः वर्तते मासतन्वोः इत्यत्र। अग्रे कथयति, न तु भृमृषीं तृचरित्सरित्तनिधनिमि मस्जिभ्य ऊः इत्युकारान्तः। उकारान्तः इति कथयति, परन्तु दीर्घमेव लिखति। वस्तुतः अत्र उः इति स्यात् खलु, ह्रस्वः। अथवा मम टीकायामेव तत्र लेखने नाम टङ्कणदोषः स्यात्, मुद्रादोषः। द्वन्द्वे घि इति पूर्वनिपातप्रसङ्गात् इति अस्ति। मासतन्वोः घिसंज्ञकः स्यात् यदि ह्रस्वान्तः स्यात्, तनु इति शब्दः प्रकृते, तर्हि अस्य पूर्वनिपातः स्यात्। अतः दीर्घान्त एव अत्र शब्दः ग्राह्यः तनु इति भावः। एवं खलु। नभोभ्रम् इति किमर्थमुक्तम्? आम्, अग्रे उदाहरणं खलु उच्यमानमस्ति। तत् अस्मिन् अस्ति इति नभस्यो मासः। एवं खलु। नभः अभ्रं भवति, तत् अस्मिन् अस्ति इति नभस्यः मासः। अतः नभस् इति शब्दात् प्रकृते यत् सूत्रम् अस्माभिः इदं पठ्यमानं वर्तते, एतेन सूत्रेण यत् इति प्रत्ययः भवति नभस्य। विभक्तिकार्यादिकं सर्वं कृत्वा नभस्यः मासः। एवं खलु। ओजस्याः तनूः इत्युक्तं। तर्हि ओजस् इति शब्दात् यत् प्रत्ययः अदन्तलक्षणे टापि सति ओजस्या स्त्रीलिङ्गे। व्याख्याता कथयति ओजस्या इति ओजो यस्याः यस्यां वा अस्ति इति ओजस्या इति उदाहरणम् अवगन्तव्यम्। समीचीनम्। ततः अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति मधोर्ञच इति। मधोः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। ञ इति लुप्तप्रथमाकं प्रथमाविभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। प्रकृते मधोः इति पञ्चम्यन्तं, च इति लुप्तप्रथमः तदुक्तं। मत्वर्थे मासतन्वोः इत्यतः मत्वर्थे इति आयाति। यत् छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च अत्र अनुवर्तते। सम्यक्। कः सूत्रार्थः इति चेत् व्याख्याता कथयति, तत्र मधुशब्दान् मत्वर्थे ञः स्यात् चात्यत्। एवं खलु। ञ इति प्रत्ययः भवति, अपि च चकारात् यत् इत्यपि भवति इति। उदाहरणं तत्र माधवः। सम्यक्। मधु अस्मिन् अस्ति इति विग्रहः कर्तव्यः। मतुवर्थः कोऽपि भवेत्। ततः तत्र मधु ञत्वात् आदिवृद्धिः, ओर्गुणः अवादेशः माधवः। यति सति तु मधव्यः। मधुय ओर्गुणः अवादेशः वान्तोयि प्रत्ययेन मधव्यः इति च रूपं सिद्ध्यति। व्याख्याता तु अन्यदेव किञ्चित् कथयति। मधव्या स्त्रीलिङ्गे कथयन्नस्ति, परन्तु मूले तु मधव्यः इति दृश्यमानं वर्तते। ओर्गुणः वान्तोयि इति अवादेशः। सम्यक्। ततः अग्रिमं सूत्रं भवति। व्याख्याता इङ्गितं करोति ओजसोहनि। मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते ओजसोहनि यत्खौ इति। तत्र ओजसः
इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अहनि इति अहन् शब्दस्य सप्तमी विभक्तेः एकवचनान्तं भवति। यत्खौ इति प्रथमाविभक्तेः एकवचनान्तं भवति। मत्वर्थे मासतन्वोः इत्यतः मत्वर्थे इत्यनुवर्तते। अपि च छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येतच्च सर्वं प्रकृते अनुवर्तते। तत्र व्याख्याता सूत्रार्थं कथयति। ओजशब्दान् मत्वर्थे यत्खौ स्तः अहन्यभिधेये अहन्यर्थे गम्यमाने इति भावः। सम्यक् उदाहरणमादौ पश्यामः, ततः व्याख्याता किं कथयति इत्यपि पश्यामः। ओजस्यम् अहः, ओजसीनं वा अहः इति शेषः। ओजसशब्दात् यत् प्रत्यये सति ओजस्यं, क्लेशः एव नास्ति। ओजसशब्दादेव ख प्रत्ययः अपि कृतः यदि, तर्हि आयनेयीनीयः फडखजगां प्रत्ययादिनाम् इत्यनेन सति ओजस ईन ओजसीन विभक्तिकार्यं सर्वं कृत्वा ओजसीनम् इति साधयामः। एवं खलु। अग्रे कथयति, ननु यद्ग्रहणं व्यर्थं खश्च इत्येव अस्ति चेन्मैव, नाम एवं न वक्तव्यं। कुतः? खश्च इत्युच्यमाने अनन्तरसूत्रविहितस्य ञमात्रस्य समुच्चयः विज्ञायेत, तस्माद् यद्ग्रहणम्। एवं खलु। इदं कारणमस्ति। अतः प्रकृते तत्र यद्ग्रहणं कर्तव्यमेव, अतीव विचिन्त्य सूत्रकारेण तत् कृतं वर्तते इति भावः। अग्रिमं सूत्रं भवति, व्याख्याता इङ्गितं करोति। वेषो यश, मूले यदि पश्यामः तर्हि तत्र सूत्रम् इत्थं भवति समग्रं। वेषो यश आदेर्भगाद्यल् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। वेषो यश आदेर्भगात्, तथा न, वेषो यश आदेः इति एकं प्रथमं पदं पञ्चम्यन्तं पञ्चमे विभक्तेः एकवचनान्तं भवति। भगात् इति अपि पञ्चमी विभक्तेः एकवचनान्तं भवति। यल् इति च प्रथमान्तं भवति। सम्यक् इत्यस्ति। तत्र वेषश्च यशश्च, एवं खलु। वेषो यशसि ते आदि अथवा आदौ स्तः यस्य तद् वेषो यश आदिः, तस्मात् वेषो यश आदिः। इतरेतरयोगगर्भबहुव्रीः, इतरेतरयोगद्वन्द्वगर्भबहुव्रीः समासः प्रकृते भवति। मत्वर्थे मासतन्वोः इत्यतः मत्वर्थे इत्यनुवर्तते। छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च सर्वं प्रकृते लभ्यते। सम्यक् इति अनुवृत्त्यादिविचारः। अधुना सूत्रार्थमादौ पश्यामः। व्याख्याता कथयति, वेषश्च यशश्च वेषो यशसि ते आदौ यस्य तस्माद् वेषो यश आदेर्भगात् प्रातिपदिकात् यल्खौ स्तः मत्वर्थे इति। तस्मात् वेषो यश आदेः भगात्, भगात् इति पञ्चम्यन्तं खलु। नाम भगशब्दः अपेक्षितः कीदृशः? तस्मात् पूर्वं वेषस् इति शब्दः स्यात् अथवा यशस् इति शब्दः स्यात्। तादृशात् भगात् भग इति शब्दात् यल् इति प्रत्ययः भवति मत्वर्थकः। लकारः स्वरार्थः इति उक्तम्। सम्यक्। मूले किमुच्यते? यथासङ्ख्यन्नेष्यते, वार्तिकं स्यात् अथवा भाष्यवचनमिदं स्यात्। नाम यथासङ्ख्यत्वं तु प्रकृते नेष्यते। वस्तुतः यथासङ्ख्यप्रवृत्तिः अत्र अस्ति वा? यल्खौ स्तः इत्युक्तं खलु। यत् इति प्रत्ययः अपि प्रकृते वर्तते। अतः वेषस शब्दात् वेषस् पूर्वकात् भगात् यल्, यशस् पूर्वकात् भगात्
ख इति यथासङ्ख्यनियमः अत्र नापेक्षितः। अतः एतम् आशयं पुरस्कृत्य एतेन उक्तं स्यात् यथासङ्ख्यं नेष्यते। वस्तुतः यदि सूत्रे एव शब्दद्वयं सूत्रे एव च प्रत्ययद्वयं तदा खलु यथासङ्ख्यविचारः क्रियते। एतावता अस्माभिः तदेव दृष्टं खलु। अनुवृत्त्या एकः प्रत्ययः स्वीकृतः, सूत्रे विद्यमानः च एकः प्रत्ययः स्वीकृतः, ततः तत्र यथासङ्ख्यनियमः यः वर्तते तस्य शङ्कावसरः भवति वा न भवेत् इति भाति। परन्तु एषः लिखितवान्, तर्हि अस्य अयमेव अभिप्रायः यत् औत्सर्गिकः यत् वर्तते प्रकृते च यः खल् वर्तते तर्हि तेन औत्सर्गिकः यत् आदौ स्वीकृतः खल् ततः स्वीकृतः, ततः वेषो यश आदेर्भगाद्यल् इति सूत्रिते तेन तत्र वेषो यश आदेः भगात् यल् खौ नैव। वस्तुतः अनुवृत्त्या तु प्रकृते खप् प्रत्ययः एव आयाति, यत् इति न आयाति। तस्मिन् विषये मम भ्रान्तिः जाता। यत् तु सूत्रे एव अस्ति। तत्र पश्यामः, यल् एवं पुनः वदामि, यल् तु सूत्रे एव अस्ति। तर्हि अनुवृत्त्या अत्र ख स्वीकृतः। तर्हि यल् खौ इति यदि सः वदति, यथा तत्र व्याख्यात्रापि उक्तं खलु, यल् खौ इति उक्त्वा सः अत्र शङ्कमानः यत् यथासङ्ख्यं नेष्यते इति। अतः अयमेव अभिप्रायः दीक्षितस्य अत्र ग्राह्यः। वस्तुतः यावत् अहं स्मरन् अस्मि, अस्माभिः यथासङ्ख्यनियमपरिगणनम् अथवा तस्य कञ्चित् ज्ञापकं पुरस्कृत्य अत्र यथासङ्ख्यनियमः नास्ति इत्यादिकं सर्वं तत्रैव दृष्टं, यत्र सूत्रे एव यत्सङ्ख्याकाः शब्दाः वर्तन्ते तावत् सङ्ख्याकाः एव प्रत्ययाः अपि यदि भवन्ति तर्हि। परन्तु एषा अपि एवमपि भवितुम् अर्हति यथासङ्ख्यनियमः इति एतादृशं प्रसङ्गम् अहं प्रथमतया पश्यन् अस्मि तत्रापि वैदिकप्रकरणे। यदि एवं गृहीतुं शक्यते तर्हि अवश्यं, नाम अस्माभिः तथापि चिन्तयितुं शक्यते। अस्तु, एवं तर्हि यथासङ्ख्यं नेष्यते इत्युक्तं यद् अत्र तद् भाष्येऽपि वचनमस्ति वा इति द्रष्टव्यम्। यथा नेष्यते इति वदति खलु, तत्र भाष्यस्य अभिप्रायपरतया इदानीम् उदाहरणं पश्यामः। वेषो बलं तदेव भगः। वेषः कोऽर्थः बलम् इत्युक्तं, तदेव भगः इत्युच्यते। अतः वेषस् इति पूर्वकत्वात् भग इति शब्दात् यत् इति प्रत्ययः। अपि वेषस् इत्यस्य यः सकारः तस्य रुत्वम् उत्वं गुणः च भवति वेषो भग, या तत्र भत्वात् अलोपः भवति वेषो भग्य इति रूपमत्र सिद्धं भवति। खप्रत्यये पक्षे तु वेषो भगीनः, तदेव खस्य ईनादेशः भवति, वेषो भगीनः इति रूपं सिद्धं भवति। एतत्तु वेषस्पूर्वकस्य भगशब्दस्य उदाहरणद्वयं दृष्टम्। अधुना यशस्पूर्वकस्य भगशब्दस्य उदाहरणं यत्प्रत्ययपक्षे यशोभग्यः, खप्रत्ययपक्षे यशोभगीनः इति वर्तते। समीचीनम्। इदानीम् अस्मिन् सूत्रे एतावानेव विशेषः अत्र वर्तते। अग्रिमं सूत्रं पश्यामः। व्याख्याता तु उदाहरणचर्चामेव कुर्वन् अस्ति। वयं सूत्रं यथापूर्वं पठामः। आम्, ख च इत्यस्ति। ख इति लुप्तप्रथमाकं पदं वर्तते, च इति अव्ययं भवति। वेषो यश आदेर्भगाद्यल् इत्यतः इति सूत्रं यल् वर्जम् अनुवर्तते। अपि च गत उदाहरणेषु मया क्वचित् यद् यत् इति उक्तं तत् परिष्करणीयं। यत् इति नास्ति, यल् इति प्रत्ययः अस्ति, लित् अयं प्रत्ययः अस्ति, लित् स्वरः तस्य प्रयोजनं भवति। तच्च अचिरेण अस्माभिः अग्रिमप्रकरणे स्वरप्रकरणे पठिष्यते।
ततः मत्वर्थे मासतन्वोः इत्यतः मत्वर्थे इत्यनुवर्तते छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमत्र अनुवर्तते। कः सूत्रार्थः इति चेत् निमित्तानि सर्वाणि अपि तानि एव सन्ति यानि वेषो यश आदेर्भगादेल् इति सूत्रे आसन् इति। तर्हि प्रकृते कथयति सूत्रद्वयं कुतः कृतं। यद्यपि उदाहरणम् अस्य तदेव भविष्यति, वेषो भगीनः यशो भगीनः इत्येव तस्य उदाहरणं भविष्यति। यदा खप्रत्ययः खलु इति अस्ति। मम पुस्तके तावत् उदाहरणानि न दृश्यन्ते, परन्तु वेषो भगीनः यशो भगीनः इमानि एव अत्र उदाहरणानि भवन्ति, नान्यानि। सम्यक्। तर्हि गतसूत्रे यत्खौ इत्यतः ख इति अनुवृत्य सर्वाणि उदाहरणानि साधितानि। प्रकृते च ख च इति इतोपि आरब्धं वर्तते। उदाहरणानि तु तानि एव। कः विशेषः स्यात् इति शङ्का जायते। पश्यामः। कथयति योगविभागः कृतः अस्ति। योगविभागः प्रायः प्रयोजनमस्ति। योगविभागः उत्तरार्थः क्रमनिरासार्थश्च इति कथयन्नस्ति खलु। नाम अग्रिमसूत्रं प्रति तत्र ख इत्यस्य अनुवर्तनं भवतु, यत् इत्यस्य न भवतु, तदर्थं क्रमनिरासार्थश्च। नाम यदि ख तत्रैव पठ्येत तर्हि शब्दद्वयं प्रत्ययद्वयं च भवति। तेन यथासङ्ख्यत्वम् आगच्छति। यथासङ्ख्यत्वे सति एव प्रत्ययप्रवृत्तिः स्यात्। अभीष्टानि सर्वाणि च रूपाणि न सिद्ध्येयुः। अतः तानीमानि अपि सिद्धिं प्राप्नुयुः इति कृत्वा प्रकृते क्रमस्य निरासार्थं यथासङ्ख्यम् इति क्रमस्य निरासार्थम् अयं योगविभागः कृतः वर्तते विचिन्त्य एव। यद्यपि गतसूत्रे अनुवृत्त्या ख इति आयातः सत्यं, परन्तु इतः परं तत्र इतः अग्रे ख इत्यस्य अनुवर्तनं भवतु, यथासङ्ख्यनियमस्य च निरासः भवतु, तदर्थं प्रकृते योगविभागः कृतः वर्तते। अथवा सूत्रमिदं लाघवेन नाम अन्यत् ख च इति सूत्रं कृतं वर्तते। अस्तु, अग्रिमं सूत्रमधुना पठामः। पूर्वैः कृतमिनयौ च इत्यस्ति। तत्र पूर्वैः इति तृतीयाविभक्तेः बहुवचनान्तं पदं भवति। कृतम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। इनयौ इति अपि प्रथमाविभक्तेः पदं भवति, परन्तु द्विवचनान्तं भवति। इनश्च यच इनयौ एवं रीत्या अत्र विग्रहः क्रियते। भवे छन्दसि इत्यतः छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च सर्वेपि अधिकाराः अत्र लभ्यन्ते। समीचीनं। व्याख्याता किं कथयति पश्यामः। सः उदाहरणचर्चामेव कुर्वन् अस्ति। तर्हि सूत्रार्थः ज्ञेयः। तृतीयासमर्थात् पूर्व इति शब्दात् कृतम् इत्यर्थे, कृतमित्यनेन अत्र किं ज्ञेयम्? अर्थः ज्ञेयः। इन इति अकारान्तता अस्ति, पश्यन्तु, अत्र अवधानं भवतु। इन इति य इति च प्रत्ययः भवति छन्दसि वेदे। सम्यक्। किमुदाहरणं? तत्र व्याख्याता इङ्गितं करोति उदाहरणं प्रति। पूर्विणेभिरिति मूलं पश्यामश्चेत् गम्भीरेभिः पथिभिः पूर्विणेभिः ये ते पन्थाः सवितः पूर्व्यासः। उदाहरणद्वयमस्ति। प्रथममन्त्रांशे पूर्विणेभिः इति भवति उदाहरणं। द्वितीयः मन्त्रांशः यः दृश्यते तत्र पूर्व्यासः इति भवति उदाहरणं। पश्यामः। इन या
इति प्रत्ययद्वयं खलु। अतः व्याख्याता कथयति पूर्वैः कृताः पूर्विणः ते, एवञ्च पूर्व्यासः पूर्विणाः इति अपि कथयति। परन्तु प्रकृते पूर्वैः कृताः इति विग्रहे पूर्व इति तृतीयान्तात्, पूर्वभिस् इति तृतीयान्तात् पूर्वैः कृतविनियोजितेन इन् इति प्रत्ययः भवति पूर्व इन, तावदेव। यस्य चैतन्येन पूर्व इत्यत्र विद्यमानस्य अन्त्यस्य अकारस्य लोपः भवति पूर्व इन्, पूर्विन्, पूर्विना इति जायते। अट्कुप्वाङ्नुम् इत्यनेन णत्वे सति पूर्विण इति सिद्ध्यति। ततः तृतीयाविभक्तेः बहुवचने प्रकृते अयं प्रयोगः पूर्विणेभिः इति जायते। यथा वेदे देवेभिः इति साध्यते खलु, तद्वत् प्रकृते पूर्विणेभिः इति भवति, एवं खलु। तद्विषये तु वयम् अग्रे पठिष्यामः, सः विषयः अग्रे आगमिष्यति। देवेभिः पूर्विणेभिः इत्यत्र किमर्थं पूर्वैः इति एवं रीत्या प्रयोगः न भवति इति। अस्तु, एवमेव तत्र पूर्व्यासः इति अस्ति खलु। पूर्व इति शब्दात् य प्रत्ययः भवति, भत्वात् अलोपः पूर्व्या इति जायते। आज्यसेरसुक् इत्यनेन सूत्रेण तत्र असुगागमः भवति, पूर्व्यास इति जायते। पूर्व्य तत्र कथं स्थितिः भवति चेत् आज्यसेरसुक् इति किं कथयति नाम अवर्णान्तात् अङ्गात् उत्तरस्य जसेः असुगागमः भवति छन्दसि विषये। सम्यक्। ब्राह्मणासः इति जसि एवं रीत्या प्रयोगः साध्यते। तर्हि प्रकृतेपि पूर्व्य जस् पूर्व्य अस् इति खलु स्थितिः भवति। असुगागमः जातः पूर्व्य अस् अस्, पूर्व्यासस् सस्य ऋतुविसर्गे सति पूर्व्यासः इति रूपं साध्यते इति विशिष्टा व्यवस्था अस्ति वेदे, एवं खलु। इति अत्र उदाहरणेषु विशेषः द्रष्टव्यः। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। सूत्रं भवति व्याख्यात्रा इङ्गितं क्रियते अद्भिः। मूलं पश्यामश्चेत् तत्र सूत्रमस्ति अद्भिः संस्कृतं। सम्यक्। तत्र अद्भिः इति तृतीयान्तं, तृतीयाविभक्तेः एकवचनान्तं भवति। संस्कृतम् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति, एवं खलु। अर्थः अत्रैव अस्ति संस्कृतमित्यर्थः। यत् छन्दसि तद्धिताः ज्ञाप्रादिविगात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। कः अर्थः? व्याख्याता कथयति तृतीयान्तात् अप् शब्दात् संस्कृतमित्यर्थे यत् स्यात्, अर्थात् यत् इति प्रत्ययः भवति। यस्येदमप्येहविः इति। अतः अत्र अप्यं यस्येदमप्यम्, अप्यं हविः इति अस्ति खलु। अप्ये इति नास्ति, तत्र अनुस्वारः अस्ति। सः किञ्चित् पाठः भ्रष्टः अस्ति। तर्हि तत्र अप् इत्यस्मात् भिस् इति भवति। क्षन्तव्यम्, अप् इति तृतीयान्तात् प्रकृते यत् इति प्रत्ययः भवति अप्य, अप्यम् इति रूपं सिद्धं भवति। अद्भिः संस्कृतम् इति अर्थे छान्दसः प्रयोगः। इङ्गितं करोति व्याख्याता सहस्रेण। मूलं पश्यामश्चेत् तत्र सूत्रं भवति सहस्रेण संमितौघः इत्यस्ति। सहस्रेण इति तृतीया, संमितौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। घः इति प्रथमान्तं भवति।
तत्र छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अनुवर्तते। आम्, कः अर्थः व्याख्याता कथयति। तृतीयान्तात् सहस्रशब्दात् सम्मितम् इत्येतस्मिन् अर्थे घ स्यात्। सम्मितः सदृशः तुल्यः इत्यर्थः। मूले उदाहरणं पश्यामः। सहस्रियासो अपान्नोर्मयः सहस्रेण तुल्याः इत्यर्थः। तर्हि सहस्रियासः इति प्रयोगः अत्र साधनीयः वर्तते। एवं खलु। सहस्रेण सम्मितम् इति विग्रहे सहस्रेण सम्मितौ घः इत्यनेन सूत्रेण घ प्रत्ययः भवति। सहस्र इय यस्य इत्यनेन अकारलोपः भवति सहस्रिय। एवं खलु। प्रथमाविभक्तेः बहुवचने आज्यसेरसुक् इत्यादिकं कृत्वा सहस्रियासः इति प्रयोगः। अतः प्रथमाविभक्ते बहुवचनस्य अयं प्रयोगः भवति। स्पष्टमुक्तवान् मूलेपि सहस्रेण तुल्याः इत्यर्थः। सहस्रेण सम्मितमिति विग्रहः क्रियते। अर्थदृष्ट्या अयमुक्तम् अस्ति। व्याख्याता कथयति। सहस्रिया इति सहस्रेण सम्मिताः सहस्रियाः यस्य चैत्यकारलोपः समिताविति पाठान्तरम्। एवं पाठान्तरमपि दृश्यते। अनुस्वारयुक्तः सूत्रे पाठः सम्मितौ इति तु अस्ति एव, परन्तु समितौ इत्यपि दृश्यते। तथा चेत् तथापि अर्थसाम्यं स्यादेव इति भाति। सम्यक्। ततः एवम् अग्रिमं सूत्रं प्रति इङ्गितं करोति व्याख्याता। मतौ मूलं पश्यामश्चेत् सूत्रं भवति मतौ च। सम्यक्। मतौ इति सप्तम्यन्तं च इति अव्ययपदं भवति। तत्र सहस्रेण सम्मितौ घः इत्यतः सहस्रेण घः इत्यनुवर्तते। छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वम् अनुवर्तते। व्याख्याता कथयति तपःसहस्राभ्यां विनीनि इत्यस्यापवादः। मूले सूत्रार्थः उक्तः सहस्रशब्दान् मत्वर्थे घस्य घप्रत्ययो भवति। एवं खलु। सहस्रम् अस्याम् अस्तीति सहस्रियः। सहस्रम् अस्य अस्याम् इति न अस्य अस्ति इति सहस्रियः। वेदे एषा व्यवस्था अस्ति। सम्यक् इति। अग्रिमं सूत्रं पश्यामः। सोममर्हति यः इत्यस्ति। सोमं द्वितीयान्तं पदं भवति। अर्हति इति क्रियापदं भवति। लटि प्रथमपुरुषस्य एकवचनं। सः इति प्रथमान्तं भवति। क्षन्तव्यः यः। छन्दसि तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वम् अनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यमानः वर्तते। द्वितीयान्तात् सोमशब्दात् अर्हति इत्यस्मिन् अर्थे यत् स्यात्। सौम्यो ब्राह्मणः। सौम्य इति सोममर्ह अर्हति इति सौम्यः मूले अपि उक्तं खलु। सौम्यो ब्राह्मणः यज्ञार्हः इत्यर्थः। सोम यागः यागविशेषः भवति खलु। अतः सः सौम्यः ब्राह्मणः इति तदर्थं तत्र प्रयोगः अथवा तत्र शब्दः प्रयुज्य नाम अयं प्रयोगः क्रियते। एतत् पदम् एतद् उदाहरणं प्रकृते सिद्ध्यति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। चतुर्थाध्यायस्य वेदसम्बद्धानि अवशिष्टानि यानि सूत्राणि तानि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां मुनित्रयन्नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
वैदिकीप्रक्रिया इत्याख्ये प्रकरणे अस्माकं क्रमे तत्र चतुर्थस्य अध्यायस्य तृतीय एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।